अथ देव्याः कवचम्। ॐ अस्य श्रीचण्डीकवचस्य ब्रह्मर्षिः अनुष्टुप्छन्दः चामुण्डा देवता अङ्गन्यासोक्तमातरो बीजं दिग्बन्धदेवतास्तत्त्वं श्रीजगदम्बाप्रीत्यर्थे सप्तशतीपाठङ्गत्वेन पाठे विनियोगः। नमश्चण्डिकायै। मार्कण्डेय उवाच। ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणां यन्न कस्यचिदाख्यातं तन्मे ब्रूहि पितामहः। ब्रह्मोवाच। अस्तु गुह्यतमं विप्र सर्वभूतोपकारकं देव्याथ गोचं पुण्यं तच्छृणुष्य महामुने। प्रथमं शैलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कुष्माण्डेति चतुर्थकं पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चाष्टमं नवमं सिद्धधात्री च नवदुर्गाः प्रकीर्तिताः। उक्तान्येतानि नामानि ब्रह्मणैव महात्मना अग्निना दह्यमानस्तु शत्रुमध्ये गतोरणे विषमे दुर्गमे चैव भयार्ताः शरणं गताः न तेषां जायते किञ्चित् अशुभं रणसङ्कटे नापदं तस्य पश्यामि शोकदुःखभयं नहि यस्तु भक्ताः श्रुतानूनं तेषां वृद्धिः प्रजायते ये त्वां स्मरन्ति देवेशि रक्षसे तान् संशयः। प्रेतसंस्था तु चामुण्डा वाराही महिषासना ऐन्द्रियगजसमारूढा वैष्णवी गरुणासना माहेश्वरी वृषारूढा कौमारी शिखवाहना लक्ष्मी पद्मासना देवी पद्महस्तहरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्राह्मी हंससमारूढा सर्वाभरणभूषिता इत्येता मातरः सर्वाः सर्वयोगसमन्विताः नानाभरणशोभाढ्या नानारत्नोपशोभिताः दृश्यन्ते रथमारूढा देव्यः क्रोधसमाकुलाः शङ्खं चक्रं गदां शक्तिं हलं च मुसलायुधं खेटकं तोमरं चैव परशुं पाशमेव च कुन्तायुधं त्रिशूलं च सार्घमायुधमुत्तमं दैत्यानां देहनाशाय भक्तानामभयाय च धारयन्त्यायुधानित्थं देवानां च हिताय वै। नमस्तेस्तु महारौद्रे महाघोरपराक्रमे महाबले महोत्साहे महाभयविनाशिनि त्राहि मां देवी दुष्प्रेक्षे शत्रूणां भयवर्धिनी प्राच्यां रक्षत मामेन्द्री आग्नेयामग्निदेवता दक्षिणे वद वाराहि नैऋत्यां खड्गधारिणी प्रतीच्यां वारुणी रक्षेद वायव्यां मृगवाहिनी उदिच्यां पातु कौमारी ऐशान्यां शूलधारिणी ऊर्ध्वं ब्रह्माणि मे रक्षेत् धस्ताद वैष्णवी तथा एवं दश दिशो रक्षेत् चामुण्डा शवमाहना जया मे चाग्रतः पातु विजया पातु पृष्ठतः अजिता वाम पार्श्वे तु दक्षिणे चापराजिता शिखामद्योतनी रक्षेद मूर्धनि व्यवस्थिता मालाधरे ललाटे च भ्रुवोरच्छेद यशस्विनी त्रिनेत्रा च भ्रुर्मध्ये यमघण्टा च नाशिके शङ्खनी च घोर्मध्ये श्रुत्रोद्धारवासिनी कपोलो कालिका रच्छेत् कर्णमूले तु शाङ्करी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रचित कौमारी कंठदेशे तु चंडिका घंटिकां चित्रघंटा च महामाया च तालुके कामाक्षी चिपकं रच्छेद वाचं मे सर्वमंगला ग्रीवायां भद्रकाली च पृष्ठवंशे धनुर्धरी नीलग्रीवाः बहिकंठे नलकां नलकूवरी स्कंदयो खर्गनी रच्छेद बाहु मे वज्रधारिणी हस्तयोर्दण्डनी रच्छेद दम्बिका चांगलेषु च नखांचूलेश्वरी रच्छेद कुच्छो रच्छेद कुलेश्वरी स्तनो रच्छेन महादेवी मनः शोकविनाशिनी हृदयललिता देवी उदरे शूलधारिणी नाभो च कामनी रच्छेद गुह्यं गुह्येश्वरी तथा पूतना कामेढ्रं गुदे महिषवाहिनी कट्यां भगवती रच्छेद जाननी विन्ध्यवासिनी जंघे महाबला रच्छेद सर्वकामप्रदायिनी गुल्फयोर्नारसिंही च पादपृष्ठे तु तेजसी पादाङ्गुलेषु श्रीरच्छेद पादाधस्तलवासिनी नखानदृष्ट्रा कराली च केशांश्चैवोर्ध्वकेशिनी रोमकूपेषु कौबेरी त्वचं वागीश्वरी तथा रक्तमज्जावसामांसान्यष्टमेधांसि पार्वती अंतराणि कालरात्रिश्च पित्तं च मुकुटेश्वरी पद्मावती पद्मकोशे कफे चूड़ामणिस्तथा ज्वालामुखी नखज्वालाम् अभेद्य सर्वसन्धिषु शुक्रं ब्रह्माणि रक्षेच्छायां छत्रेश्वरी तथा अहंकारं मनोबुद्धिं दक्षिणमे धर्मधारिणी प्राणापानो तथा व्यानबुदानं च समानकं वज्रहस्ता च मे रक्षेत् प्राणं कल्याणशोभना रसे रूपे च गन्धे च शब्दे स्पर्शे च योगिनी सत्त्वं रजस्तमश्चैव रक्ष्यन्नारायणी सदा आयु रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं च लक्ष्मीं च धनं विद्यां च चक्रिणी गोत्रमिन्द्राणि मे रक्षेत् पशून् मे रक्ष चण्डिके पुत्रान् रक्षेन् महालक्ष्मीर्भार्यां रक्षतु भैरवी पन्थानं सुता रक्षेन् मार्गं क्षेमकरी तथा राजद्वारे महालक्ष्मीर्विजया सर्वतः स्थिता रक्षाहीनं तु यत्सानं वर्जितं कवचेन तु तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पद्मेकं न गच्छेत्तु यदिच्छेषु भवात्मनः कवचेनावृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभस्य विजयः सर्वकामिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमैश्वर्यमतुलं प्राप्स्यते भूतले पुमान् निर्भयो जायते मर्त्यः संग्रामेष्वपराजितः
त्रैलोक्ये तु भवेत्पूज्यः कवचेनावृतः पुमान्। इदं तु देव्याः कवचं देवानामपि दुर्लभं। यः पठेत्प्रयतो नित्यं त्रिसन्ध्यं श्रद्धयान्वितः दैवी कला भवेत्तस्य त्रैलोक्येष्वपराजितः। जीवेत वर्षशतं साग्रम् अपमृत्युविवर्जितः। नश्यन्ति व्याधयः सर्वे लूताविस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषम्। अभिचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूचराखेचराश्चैव सह जलजाश्चोपदेशिका सहजा कुलजामाला डाकिनी शाकिनी तथा अन्तरिक्षचराघोरा डाकिन्यश्च महाबलाः ग्रहभूतपिशाचाश्च यच्च गन्धर्वराक्षसाः ब्रह्मराक्षसवेतालाः कुष्माण्डाभैरवादयः नश्यन्ति दर्शनात्तस्य कवचे हृदि संस्थिते मानोऽनन्तर्भवेद्राज्ञस्तेजोवृद्धिकरं परं यशसा वर्धते सोऽपि कीर्तिमण्डितभूतले जपेत सप्तशतीं चण्डीं कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते शैलवकाननं तावत् तिष्ठति मेदिन्यां सन्ततिः पुत्रपौत्रिकी देहान्ते परमं स्थानं यत्तुर्लभं प्राप्नोति पुरुषो नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते। ओम श्री जगदम्बार्पणमस्तु। अथ अर्गलास्तोत्रम्। ओम अस्य श्री अर्गलास्तोत्रमन्त्रस्य विष्णुऋषिः अनुष्टुप्छन्दः श्री महालक्ष्मीर्देवता श्री जगदम्बा प्रीतये सप्तशती पाठङ्गत्वेन पाठे विनियोगः। ओम नमः शण्डिकायै। मार्कण्डेय उवाच ओम जयन्ती मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा सुधा नमोस्तुते। जय त्वं देवी चामुण्डे जय भूतार्तिहारिणी जय सर्वगते देवी कालरात्रि नमोस्तुते। मधुकैटभि विद्रावे विधात्रे वरदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि महिषासुरनिर्नाशे भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि रक्तबीजवदे देवी चण्डमुण्डविनाशिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि शुम्भस्यैव निशुम्भस्य धूम्राक्षस्य मर्दिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि वन्दिताङ्घ्रि देवी सर्वसौभाग्यदायिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि अचिन्त्यरूपचरिते सर्वशत्रुविनाशिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि अतेभ्यः सर्वदा भक्त्या चण्डिके दुरितापहे। रूपं देहि जयं देहि यशो देहि दिशो जहि त्वद्भो भक्तिपूर्वत्वं तां चण्डिके व्याधिनाशिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि चण्डिके सततं ये त्वामर्चयन्ति भक्तितः। रूपं देहि जयं देहि यशो देहि दिशो जहि देहि सौभाग्यमारोग्यं देहि मे परमं सुखं। रूपं देहि जयं देहि यशो देहि दिशो जहि विधेहि दुष्टां नाशं विधेहि बलमुच्चकैः। रूपं देहि जयं देहि यशो देहि दिशो जहि विधेहि देवि कल्याणं विधेहि परमां श्रियं। रूपं देहि जयं देहि यशो देहि दिशो जहि सुरश्रेवरत्ननिगृष्टचरणेऽम्बिके। रूपं देहि जयं देहि यशो देहि दिशो जहि विद्यावन्तं विशेषवन्तं लक्ष्मीमन्तं जनं कुरु। रूपं देहि जयं देहि यशो देहि दिशो जहि प्रचण्डदैत्यदर्पग्ने चण्डिके प्रणताय मे। रूपं देहि जयं देहि यशो देहि दिशो जहि चतुर्भुजे चतुर्वक्त्र संस्थिते परमेश्वरि। रूपं देहि जयं देहि यशो देहि दिशो जहि कृष्णेन संस्कृते देवी सत्सद्भक्त्या सदाम्बिके। रूपं देहि जयं देहि यशो देहि दिशो जहि हिमाचलसुतानाथ संस्थिते परमेश्वरि। रूपं देहि जयं देहि यशो देहि दिशो जहि इंद्राणी प्रतब्धाव पूजिते परमेश्वरि। रूपं देहि जयं देहि यशो देहि दिशो जहि देवी प्रचण्ड दोर्दण्ड दैत्यदर्पविनाशिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि देवी भक्तजनोद्दामोदत्तानन्दोदयम्बिके। रूपं देहि जयं देहि यशो देहि दिशो जहि पत्नीं मनोरमां देहि मनोवृत्तानुसारिणीं तारिणीं दुर्गसंसार सागरस्य क्रोद्भुवाम्। इदं स्तोत्रं पठित्वा तु महास्तोत्रं पठेन्नरः सप्तशतीसङ्ख्या वरमाप्नोति सम्पदाम्। ॐ श्रीजगदम्बार्पणमस्तु। अथ कीलकम्। ॐ अस्य श्रीकीलकमन्त्रस्य शिवऋषिः अनुष्टुप्छन्दः श्रीमहासरस्वतीदेवता श्रीजगदम्बाप्रीत्यर्थं सप्तशतीपाठङ्गत्वेन पाठे विनियोगः। ओम नमः चण्डिकायै। मार्कण्डेय उवाच ओम विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुके त्रयप्रातनिमित्ताय नमः सोमार्थधारिणे सर्वमेतद्जानीयान् मन्त्राणामपि कीलकं सोऽभिक्षेमं वाप्नोति सततं जाप्य तत्परः सिद्ध्यत्युच्चाटनादीनि वस्तूनि सकलान्यपि एतेन स्तोतां देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रनोषधं तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकं समग्राण्यपि सिद्धन्ति लोकसङ्कामि मां हरः कृत्वा निमन्त्रयामास सर्वमेवम् इदं शुभं स्तोत्रं वै चण्डिकायास्तु तच्चगुप्तं चकारसः समाप्तिर्न पुण्यस्य तामधामन्यन्त्रिणां स्वभिक्षेमं वाप्नोति सर्वमेवं न संशयः
कृष्णायां वा चतुर्दश्याम् अष्टम्यां वा समाहितः ददाति प्रतिगृह्णाति नानथैष्या प्रसीदति इत्थं रूपेण कीलेन महादेवेन कीलितं यो निष्कीलां विधायैनां नित्यं जपति संस्कृतं स सिद्धः स गणः सोऽपि गन्धर्वो जायते नरः न चैवाप्यतस्तस्य भयं क्वापि जायते नापि मृत्युविषं याति मृतं मोक्षं वाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञातव्ये सम्पन्नम् इदं प्रारभ्यते बुधैः सौभाग्यात् यत्किञ्चित् दृश्यते लरनाजने तत्सर्वं तत्प्रसादेन तेन जाप्यम् इदं शुभं शनैः तु जप्यमानेऽस्मिन् स्तोत्रे सम्पत्तिरुच्चकैः भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यं यत्प्रसादेन सौभाग्यारोग्यसम्पदः शत्रुहानि परमोच्छस्त्वेते सा न किं जनैः ॐ श्रीजगदम्बार्पणमस्तु। अथ सप्तशतीन्यासः प्रथममध्यमोत्तरचरित्राणां ब्रह्मविष्णुरुद्रार्षयः श्रीमहाकाली महालक्ष्मी मा सरस्वत्यो देवताः गायत्रुष्णिकनिष्ठुपश्छन्दांसि नन्दा शाकम्भरी भीमाः शक्तयः रक्ततन्त्रिका दुर्गा भ्रामर्यो बीजानि अग्निवायुसूर्यास्तत्त्वानि ऋग्यजुः सामवेदाध्यानानि सकलकामनासिद्धये श्रीमहाकाली महालक्ष्मी महासरस्वती देवता प्रीत्यर्थे सप्तशती न्यासे विनियोगः। ॐ खड्गनी शूलिनी घोरा गदनी चक्रनी तथा शंखनी चापनी बाणा वशुंडी परगायुधा अंगुष्ठाभ्यां नमः। ॐ शूलेन पाहिनो देवी पाहि खड्गेन जाम्बिके घण्टास्वरेण न पाहि चापज्ञानीश्वरेण च तर्जनीभ्यां नमः। ॐ प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनाथ शूलस्य उत्तरस्यां तथेश्वरी मध्यमाभ्यां नमः। ॐ सौम्यानि यानि रूपाणि त्रैलोके विचरन्ति ते यानि चात्रघोराणि तिरच्छांश्मा तथा भुवम् अनामिकाभ्यां नमः। ॐ खड्गशूलगदादीनि याञ्चास्त्राणि त्र्यम्बिके करपल्लवसङ्गीनि तैस्मान् रक्ष सर्वतः कनिष्ठिकाभ्यां नमः। ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयविस्त्राहिनो देवी दुर्गे देवी नमोस्तुते करतलपृष्ठाभ्यां नमः। ॐ खड्गनी शूलिनी घोरा गदनी चक्रणी तथा शंखनी चापनी बाणा वसुंडी परगायुधा हृदयाय नमः। ॐ शूलेन पाहिनो देवी काय पाहि खड्गेन चापिके घण्टास्वरेण न पाहि चापज्ञानीश्वरेण च शिरिषे स्वाहा। ॐ प्राच्यां रक्ष प्रतीच्यां च चण्डिके रक्ष दक्षिणे ब्राह्मणेनाथ शूलस्य उत्तरस्यां तथेश्वरी शिखायै वखट। ॐ सौम्यानि यानि रूपाणि त्रैलोके विचरन्ति ते यानि चात्रघोराणि तिरच्छांश्पांश्ता भुवं कवचाय हुम्। ॐ खड्गशूलगदादीनि याञ्चास्त्रन्त्यम्बिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः नेत्रत्रयाय बहुखट। ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयविस्त्राहिनो देवी दुर्गे देवी नमोऽस्तुते अस्त्राय फट। ध्यानम् विद्योत्तां समप्रभां मृगपतिस्कन्धस्थितां भीषणां कन्याभिः करवालखेटविलसधस्ताभिरासेवितं हस्तैश्चक्रगदाशिखेटविशिखांश्च चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। श्रीदुर्गाय नमः। प्रथमोत्सवः। ॐ प्रथमचरित्रस्य ब्रह्मर्षिः महाकाली देवता गायत्री छन्दः नन्दाशक्तिः रक्ततन्त्रिका बीजम् अग्निस्तत्त्वं ऋग्वेदः स्वरूपं श्रीमहाकाली प्रीत्यर्थे प्रथमचरित्रपाठे विनियोगः। श्रीमहाकाल्यै नमः। खड्गं चक्रगदेषु चापपरिगान् शूलं भुशुण्डीं शिरः शङ्खं सन्ददतीं करस्त्रिनयनां सर्वाङ्गभूषावृतां नीलाश्मद्युतिमास्य पाददशकां सेवे महाकालिकां यामस्तौत्वपि ते हरौ कमलजो हन्तुं मधुं कैटभम्। ॐ नमश्चण्डिकायै। ॐ ऐं मार्कण्डेय उवाच
सावर्णिः सूर्यतनयो यो मनुः कथ्यतेष्टमः निशामे तदुत्पत्तिं विस्ताद्गततो मम महामायानुभावेन यथा मनमन्तराधिपः स बभूव महाभागः सावर्णिस्तनयो रवेः स्वारौच्यन्तरे पूर्वं चैत्रवंशसमुद्भवः सुर्थो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य पालयतः सम्यक् प्रजाः पुत्राणि वोरथान् बभूवुः शत्रवो भूपाः कोलाविद्धन्ति नस्तदा तस्य तैर्भवं युद्धम् अतिप्रबलदण्डिनः न्यूनैरेप्स्तैर्युद्धे कोलाविद्धन्ति विर्जितः ततः स्वपुरमायातो निजदेशाधिपोऽभवत् आक्रान्तः स महाभागस्तैस्तदा प्रबलार्भिः अमात्यैर्बलभुदुष्टैः दुर्बलस्य दुरात्मभिः कोशो बलं चापहृतं तत्रापि स्वपुरे ततो मृगया व्याजेन हृत्स्वाम्य स भूपतिः एकाकी मारुह्य जगाम गहनं वनं स तत्राच्छिद्विजवर्यस्य मेधशः प्रशान्तस्वापदाकिरणं मुनिशिष्योपशोभितं तस्थो कञ्चित्कालं च मिनुना तेन तत्कृतः इतश्चेतस्य विचरंश्च तस्मिन्मुनिवराश्रमे शोच्यन्त तदा तत्र ममत्वाकृष्टचेतनः मत्पूर्वैः पालितं पूर्वं मया हीनं पुरं हि तत् मद्भृत्यैस्तद्वृत्तैर्धर्मतः पाल्यतेन वा न जाने स प्रधानो मे शूरहस्ति सदामदः मम वैरिवशं यातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तं ध्रुवन्त्यत्य कुर्वन्त्यन्यमहीभृताम् असम्यग्भ्यः शीलैस्तैः कुरोद्भिः सततं वयं सञ्चितः सोतिदुःखेन क्षयं कोशो गमिष्यति एतच्चान्नच तदतं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्वमेकं ददर्शुषः स पृष्टस्तेन कस्तुम्भो हेतुश्चागमनेत्रकः स शोक इव कस्मात् त्वं धर्मणा इव लक्ष्यसे इत्याकर्णभचस्तस्य भूपतेः प्रणयोदितं प्रत्युवाच ततं वैश्य प्रश्रयामनतो नृपं वैश्य उवाच समाधिन्नां वैश्योऽहम् उत्पन्नो धननां कुले पुत्रदारेण दत्तस्य भन्लोभाद् साधुभिः विहीनस्य धनुर्धारैः पुत्रैरादाय मेधनं वनमव्यागतो दुःखी नृत्यशाप्तबन्धुभिः सोऽहं न वेद्मि पुत्राणां कुशलाकुशलात्मिकां प्रवृत्तिं स्वजनानां च दाराणां च संस्थितः किं तेषां गृहेक्षेमम् अच्छेमं किं न साम्प्रतं कथं ते किन्न त्रिवृत्ताः दुर्वृत्ताः किं न मे सुताः राजोवाच येन रस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहम् अनुमधनाति मानसं वैश्य उवाच एवमेतत् प्रायः भवानसमद्गतं वचः किं करोमि न बध्नाति मम निःश्रुतां मनः ये हि सन्तत्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दितेषु मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्प्रेम प्रवणं चित्तं प्रियणोष्वपबन्धुषु तेषां कृते मनीश्वासो दुर्वनश्यं च जायते करोमि किं यन्न मनस्ते स्वप्रीतिनिष्ठुरं मार्कण्डेय उवाच ततस्थो सहितविप्रयत्नं मुनिं समुपस्थितौ समाधिन्नां वैश्यसौ सतपार्थिव तत्तमः कृत्वा ततोत्थान्यायं यथार्हं तेन संविदम् उपविष्टो कथाः काश्चिच्च कतुर्वैश्यपार्थिवो राजोवाच भगवंस्त्वामहं प्रष्टुम् इच्छाम्येकं वदस्व तत् दुःखायं यन्मे मनसः स्वचित्ताय ततां विना मम त्वं गतराज्यस्य राज्याङ्गेषु अखिलेष्वपि जानतोऽपि यथाकिश्य किमेतन्मुनिसत्तमः अयं च निकृतः पुत्रः दारैर्भृतः तथोज्झितः स्वजनेन च सन्तप्तस्तेर्सहार्ति तथाप्यति एवमेष तथाहं च द्वावप्यत्यन्तदुःखितो दृशदोषेऽपि विषये ममत्वाकृशमानसो तत्किमेतन्महाभाग यनमोहो ज्ञानिनोरपि ममास्ति च भवेत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषये गोचरे विशेष्य महाभाग यात्येवं पृथक् पृथक् दिवान्धा प्राणिनः केचिद् रात्राबन्धा तथा परे केचिद्वा तथा रात्रौ प्राणिनस्तुलदृष्टयः ज्ञानिनो मुञ्जा सत्यं किं तेन हि केवलं यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां चेत्तेषां तुल्यमन्य तथोभयोः ज्ञानविशदपश्येतां पतङ्गाञ्छावचञ्चुषु कर्मोच्छादितात्मोहात् पीड्यमानान् विशुधा मानुषा मुनिजिभ्याग्रह शाभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्यत्वान् किं न पश्यसि तथापि मम तावर्ते मोहगर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नातृस्मयः कार्ये योगनिद्रा जगत्पतेः महामाया हरेश्चैषा तया सम्मोह्यते जगत् ज्ञानिनामप्येतांशी देवी भगवती हिता बलादाकृष्यमोहाय महामाया प्रयच्छति तया विश्वते विश्वं जगदेतच्चराचरं तैषा प्रसन्नावर्ता नृणां भवति मुक्तये सा विद्या परमा मुक्तिर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन्कायिता देवी महामायेति यां भवान् ब्रवीत कथमुत्पन्ना सा क्रमाश्यास्य किं द्विज यत्प्रभावा तथा देवी यत्स्वरूपा यदुद्भवा तत्त्वं श्रोतुमिच्छामि तत्त्वब्रह्म विदाम्बर ऋषिरुवाच नित्युत्थातमूर्तिस्तया सर्वमिदं ततं तथापि तत्त्वमुत्पत्तिर्बहुधा श्रूयतां मम
देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा उत्पन्ने तदा लोके सा नित्याप्यवधीयते योगनिद्रां यदा विष्णुर्जगत्ते कारणवीकृते आस्तिर्शेषमविजत् कल्पान्ते भगवान् प्रभु तदा दावतरो घोरो विख्यातो मत्कैरभो विष्णुकर्णमरोद्भूतो हन्तुं ब्रह्माण्डमुद्यतो स नाभिकमले विष्णोः इष्टतो ब्रह्मा प्रजापतिः दृष्ट्वा तावतरो चोग्रो प्रसत्तं च जनार्दनं दुष्टावियोगनिद्रां तामेकाग्रधियस्ततः विबोधनाथाय हरिनेत्रकृतालयां विश्वेश्वरीं जगद्धात्रिसंहारकारिणीं निद्रां भगवतीं विष्णोरतुलां ते स प्रभुः ब्रह्मोवाच त्वं स्वाहा त्वं सुधा त्वं हि विषटकारः सुरात्मिका सुधा त्वमिच्छ्रे नित्ये त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वयितद्धरते विश्वं त्वयितत्सृजते जगत् त्वयितत्पालते देवी त्वमस्तन्ते च सर्वदा विशिष्टो सृष्टरूपा त्वं स्थितरूपा च पालने तथा संहृतरूपां ते जगतोऽस्य जगन्मये महाविद्या महामाया महामेधा महास्मृतिः महामोहा च भवती महादेवी महाद्वयी प्रकृतिस्त्वं च सर्वस्य गुणत्रयविभावने कालरात्रिर्महारात्रिर्मोहरात्रिश्च दारुणा त्वं श्रीत्वमीश्वरी त्वं भिस्त्वं बुद्धिर्बोधलक्षणा लज्जापुष्टितातुष्टित्वं शान्ति शान्तिरेव च खर्गणी शूलिनी घोरा गदनी चक्रणी तथा शङ्खनी चापनी बाणा विशुण्डी परिघायुधा सौम्या सौम्यता शेषा सौम्येभ्यस्त्वति सुन्दरी परापराणां परमा त्वमेव परमेश्वरी यच्च किञ्चित् क्वचित् वस्तु सद्वाखिलात्मिके तत् सर्वस्य या शक्तिः सात्वं किं स्त्वयि तदा या त्वया जगत्सृष्टा जगत्पात्रज्योतिगत स्वप्निद्रावशं नीतः कस्त्वामि स्तोत्रमिहेश्वरः विष्णुः शरीरग्रहणः महमीशान एव च कारिताते तो तस्वां कस्तोतुं शक्तिमान् भवेत् सात्मित्थं प्रभावैः स्वैरुदारदेवी संस्तुता मोहेतो दुरादर्थावसरो मधुकैटभो प्रबोधं च जगत्स्वामी नीतामच्युतो लघु बोधस्य क्रियतामस्य हन्तमेतो महासुरो ऋषिरुवाच एवं स्तुता तथा देवी तामसी तत्र वेदसा विष्णोः प्रबोधनाथाय नियन्तं मधुकैटभो नेत्राशुनाचिका बाहो हृदयभ्यस्तथोरसः निर्गम्य दर्शने तस्थो ब्रह्मणो व्यक्तजन्मनः उतस्थो च जगन्नाथः तया मुक्तो जनार्दनः एकान्वे शयना ततः तद्दृशे जतो मधुकैटभो दुरात्मानामतिवीर्य पराक्रमं क्रोधरक्ते क्षणावत्तं ब्रह्माणञ्जनितोद्यमो समुत्थाय ततस्ताभ्यां युविधे भगवान् हरिः पञ्चवर्षसहस्राणि बाहुप्रणो विभुः तावप्यद्ब्रुवन्मत्तो महामाया विमोहितो उक्तवन्तो ब्रतस्मत्तो प्रीतामिति केशवं श्रीभगवानुवाच भवेतामति मे तुष्ट मम मध्याविभावपि किमन्येन मरेणात्र एतावद्धृतं मम ऋषिरुवाच वञ्चिताभ्यामिति तदा सर्वमापो मयं जगत् विलोक्यताभ्यां गदितो भगवान् कमलेक्षणः आवाह्यन यत्रोर्विसरलेन परिप्रता ऋषिरुवाच तथेत्युक्ता भगवता शङ्खचक्रगदाभृता कृत्वा चक्रेण वैच्छिन्ये जगनेश ऋषितयोः एवमेषा समुत्पन्ना ब्रह्मणा संहिता स्वयं प्रभावमस्या देव्याः भूय शृणु वदामि ते ऐं ओम जय जय श्री मार्कंडेय पुराणे श्रावणिके मन्वन्तरे देवी महात्म्ये प्रथमोत्सवः हरि ओम तत्तत्यासन्तमं यजमानस्य कामाः शरणागतदीनार्तपरित्राणपरायणे सर्वस्यार्थ हरे देवी नारायणि नमोऽस्तुते श्रीजगदम्बार्पणमस्तु।